हरिः ॐ श्रीगुरुभ्यो नमः। ॐ श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीपादवल्लभ श्रीनृसिंहसरस्वती श्रीगुरुदत्तात्रेयाय नमः। ॐ द्रां दत्तात्रेयाय नमः। ఎవరైతే గురువును హరిహర బ్రహ్మల యొక్క అవతారం అని ఎంచెదరో వారే ధన్యులు అని శ్రీ సాయిబాబా తెలిపారు. ఆ హరిహర బ్రహ్మల ఏకైక స్వరూపమే ఆదిగురువు శ్రీ దత్తాత్రేయుడు. ఆ దత్తాత్రేయ గురు సామ్రాట్ విశేషించి స్మరణమాత్ర సంతుష్టుడు, చెంతచేరే భక్త సులభుడు. నవవిధ భక్తులలో అతి సునాయాసంగా ఆచరింపదగినవి శ్రవణం, స్మరణం. భక్తి శ్రద్ధలతో వినినా స్మరించినా భగవంతుడు ప్రసన్నుడవుతాడు. అందుకే సర్వతీర్థ నయనానందప్రదాయములైన శ్రీ దత్తాత్రేయుని పాదుకాకమలములను మన మనస్సుతో ఆత్మతో లగ్నం చేసి స్మర్తృగామి అయిన అత్రి అనసూయానందనుడైన శ్రీ దత్తాత్రేయ సహస్రనామ స్తోత్రాన్ని శ్రవణం చేసి తత్కృపకు అందరూ పాత్రులు కావాలని మా ఆకాంక్ష. జై గురుదత్త, జై గురుదత్త. అథ శ్రీ దత్తాత్రేయ సహస్రనామ స్తోత్రం. सूत उवाच शृण्वन्तु मुनयः सर्वे दत्तात्रेयपरायणाः आत्रेयस्य परं गुह्यम् अभिधानसहस्रकम् अथ ज्ञानं प्रवक्ष्यामि ज्ञानानामुत्तमोत्तमं सर्वसिद्धिकरं चैव जनानां दत्तवर्त्मनां नाम्नां सहस्रं दिव्यानां दत्तात्रेयस्य योगिनः तदहं परमं पुण्यं प्रवक्ष्ये पापनाशनम् दत्तदत्तेति नाम्नैव मुच्यते सर्वकिल्बिषं परं स्थानमवाप्नोति शाश्वतं सहजं जनः. अस्य श्रीदत्तात्रेयसहस्रनामस्तोत्रमहामन्त्रस्य परमहंसऋषिः अनुष्टुप्छन्दः श्रीमद्दत्तात्रेयपरमात्मा देवता ओमिति बीजम् दम् इति शक्तिः तम् इति कीलकं यम् इति व्यापकः श्रीदत्तात्रेयप्रीत्यर्थे जपे विनियोगः. अथ भूतसिद्धिः परिपूर्णे चिदाकारे निर्विकल्पे निरञ्जने सर्वभूतलयं दृष्ट्वा भूतशुद्धिः प्रजायते. अथ प्राणप्रतिष्ठा अहमेव परं सारं सारात् सारतरं परं सृष्टिसंहारनिर्मुक्तं निर्विकारं निराश्रयं सोऽहं ब्रह्मेतिदं सर्वं ज्ञानमध्यात्मचिन्तनं प्राणप्रतिष्ठनामाख्यं योगिनां ज्ञानवादिनाम्. अथ न्यासः. ॐ श्रीमद्दत्तात्रेयाय मङ्गलमूर्तये अङ्गुष्ठाभ्यां नमः. ॐ श्रीमद्दत्तात्रेयाय आनन्दमूर्तये तर्जनीभ्यां नमः. ॐ श्रीमद्दत्तात्रेयाय आदिगुरुमूर्तये मध्यमाभ्यां नमः. ॐ श्रीमद्दत्तात्रेयाय अवधूतमूर्तये अनामिकाभ्यां नमः. ॐ श्रीमद्दत्तात्रेयाय दिगम्बरमूर्तये कनिष्ठिकाभ्यां नमः. ॐ श्रीमद्दत्तात्रेयाय परब्रह्ममूर्तये करतलकरपृष्ठाभ्यां नमः.
ॐ श्रीमद्दत्तात्रेयाय परब्रह्ममूर्तये हृदयाय नमः। ॐ श्रीमद्दत्तात्रेयाय आदिमूर्तये शिरसे स्वाहा। ॐ श्रीमद्दत्तात्रेयाय परमात्मने शिखायै वषट्। ॐ श्रीमद्दत्तात्रेयाय सच्चिदानन्दमूर्तये कवचाय हुम्। ॐ श्रीमद्दत्तात्रेयाय विश्वरूपाय नेत्रत्रयाय वौषट्। ॐ श्रीमद्दत्तात्रेयाय परब्रह्ममूर्तये अस्त्राय भट्। ॐ भूर्भुवस्सुवरोम् इति दिग्बन्धः। अथ ध्यानम्। मालाकमण्डलुरथः करपद्मयुग्मे मध्यस्थपाणियुगलेडमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तमत्रिवरदं भुजषट्कयुक्तम्। काषायवस्त्रं करदण्डधारिणं कमण्डलुं पद्मकरेण शङ्खं चक्रङ्गदाभूषितभूषणाङ्गं श्रीपादराजं शरणं प्रपद्ये। दिगम्बरं भस्मविलेपिताङ्गं बोधात्मकं मुक्तिकरं प्रसन्नं निर्मानसं श्यामतमं भजेऽहं दत्तात्रेयं ध्यानसमाधियुक्तम्। कृते जनार्दनो देवः त्रेतायां रघुनन्दनः द्वापरे रामकृष्णौ च कलौ श्रीपादवल्लभः। दत्तात्रेय दशनामालु। ॐ रां दत्तात्रेयाय दिगम्बराय नमः। ॐ रां दत्तात्रेयाय चिदम्बराय नमः। ॐ रां दत्तात्रेयाय अवधूताय नमः। ॐ रां दत्तात्रेयाय अत्रिवरदाय नमः। ॐ रां दत्तात्रेयाय आदिगुरवे नमः। ॐ रां दत्तात्रेयाय परमात्मने नमः। ॐ रां दत्तात्रेयाय परब्रह्मणे नमः। ॐ रां दत्तात्रेयाय सच्चिदानन्दमूर्तये नमः। ॐ रां दत्तात्रेयाय विश्वरूपाय नमः। ॐ रां दत्तात्रेयाय आत्मरूपाय नमः। दत्तात्रेय षोडशनामालु। ॐ रां श्री योगिराजाय नमः। ॐ रां श्री अत्रिवरदाय नमः। ॐ रां श्री दत्तात्रेयाय नमः। ॐ रां श्री कालाग्निशमनाय नमः। ॐ रां श्री योगिजनवल्लभाय नमः। ॐ रां श्री लीलविश्वम्भराय नमः। ॐ रां श्री सिद्धराजाय नमः। ॐ रां श्री ज्ञानसागराय नमः। ॐ रां श्री विश्वम्भरावधूताय नमः। ॐ रां श्री मायामुक्तावधूताय नमः। ॐ रां श्री मायायुक्तावधूताय नमः। ॐ रां श्री आदिगुरवे नमः। ॐ रां श्री शिवरूपाय नमः। ॐ रां श्री देवदेवाय नमः। ॐ रां श्री दिगम्बराय नमः। ॐ रां श्री कृष्णश्यामकमलनयनाय नमः। हरिः ॐ। दत्तात्रेयो महायोगी योगीशश्चामरप्रभुः मुनिर्दिगम्बरो बालो मायामुक्तो मदापहः अवधूतो महानाथः शङ्करो मरवल्लभः महादेवश्चादिदेवः पुराणप्रभुरीश्वरः सत्त्वकृत्सत्त्वभृद्भावः सत्त्वात्मा सत्त्वसागरः सत्त्ववित् सत्त्वसाक्षी च सत्त्वसाध्यो मराधिपः भूतकृद्भूतभृच्चैव भूतात्मा भूतसम्भवः भूतभावश्च भावश्च भूतविद्भूतकारणम् भूतसाक्षी प्रभूतश्च भूतानां परमागतिः भूतसङ्गविहीनात्मा भूतात्मा भूतशङ्करः भूतनाथो महानाथश्चादिनाथो महेश्वरः
सर्वेश्वरः सर्वभूतनिवासात्मा भूतसन्तापनाशनः सर्वात्मा सर्वभृत्सर्वः सर्वज्ञः सर्वनिर्णयः सर्वसाक्षी बृहद्भानुः सर्ववित् सर्वमङ्गलः शान्तः सत्यः समः पूर्णो ह्येकाकी कमलपतिः रामो रामप्रियश्चैव विरामो रामकारणम् शुद्धात्मा पावनोऽनन्तः प्रतीतः परमार्थभृत् हंससाक्षी विभुश्चैव प्रभुः प्रलय एव च सिद्धात्मा परमात्मा च सिद्धानां परमागतिः सिद्धिसिद्धिश्च साध्यश्च साधनश्चोत्तमायनः सुलक्षणः सुमेधावी विद्यावान् विगतान्तरः विज्वरश्च महाबाहुः बहुलानन्दवर्धनः अव्यक्तपुरुषः प्राज्ञः परज्ञः परमार्थदृक् परापरविनिर्मुक्तो युक्तस्तत्त्वप्रकाशवान् दयावान् भगवान् भावी भावात्मा भावकारणं भवसन्तापनाशश्च पुष्पवान् पंडितो बुधः प्रत्यक्षवस्तु विश्वात्मा प्रत्यग्ब्रह्म सनातनः प्रमाणविगतश्चैव प्रत्याहारनियोजिकः प्रणवः प्रणवातीतः प्रमुखः प्रलयात्मकः मृत्युञ्जयो विविक्तात्मा शङ्करात्मा परं वपुः परमस्तमविज्ञेयः परमात्मनि संस्थितः प्रबोधकलनाधारः प्रभावः प्रवरोत्तमः चिदम्बरश्चिद्विलासः चिदाकाशश्चिदुत्तमः चित्तचैतन्यचित्तात्मा देवानां परमागतिः अचेत्यश्चेतनाधारः चेतनाचित्तविक्रमः चित्तात्मा चेतनारूपो लसत्पङ्कजलोचनः परब्रह्म परं ज्योतिः परं धाम परं तपः परं सूत्रं परं तन्त्रं पवित्रं परमोहवान् क्षेत्रज्ञः क्षेत्रगः क्षेत्रं क्षेत्राधारः पुरञ्जनः क्षेत्रशून्यो लोकसाक्षी क्षेत्रवान् बहुनायकः योगीन्द्रो योगपूज्यश्च योग्यश्चात्मविदां शुचिः योगमायाधरस्थाणुः अचलः कमलापतिः योगेशो योगनिर्माता योगज्ञानप्रकाशनः योगपालो लोकपालः संसारतमनाशनः गुह्यो गुह्यतमो गुप्तिः मुक्तो युक्तो सनातनः गहनो गहनाकारो गम्भीरो गणनायकः गोविन्दो गोपतिर्गोप्ता गोभागो भावसंस्थितः गोसाक्षी गोतमारिश्च गान्धारो गगनाकृतिः योगयुक्तो भोगयुक्तः शङ्कायुक्तः समाधिमान् सहजः सकलेशानः कार्तवीर्यवरप्रदः तरजो परेशः परमोदारो प्रत्यक्चैतन्यदुर्गमः दुरादर्शो धुरावासो धूरत्वपरिनाशनः वेदविद्वेदकृद्वेदो वेदात्मा विमलाशयः विविक्तसेवी संसारश्रमनाशन एव च ब्रह्मयोनिः बृहद्योनिः विश्वयोनिर्विदेहवान् विशालाक्षो विश्वनाथो हाटकाङ्गदभूषणः अबाध्यो जगदाराध्यो जगदार्जवपालनः जनवान् धर्मी धर्मगो धर्मवर्धनः अमृतः शाश्वतः साध्यः सिद्धितः सुमनोहरः खलु ब्रह्मा खलु स्थानो मुनीनां परमागतिः उपद्रष्टा च श्रेष्ठश्च शुचिर्भूतस्त्वनामयः वेदसिद्धान्तवेद्यश्च मानसाह्लादवर्धनः
देहादन्यो गुणादन्यो लोकादन्यो विवेकवित् दुष्टस्वप्नहरश्चैव गुरुर्गुरुवरोत्तमः कर्मी कर्मविनिर्मुक्तः सन्न्यासी साधकेश्वरः सर्वभावविहीनश्च तृष्णासङ्गनिवारकः त्यागी त्यागवपुस्त्यागः त्यागदानविवर्जितः त्यागकारणः त्यागात्मा सद्गुरुः सुखदायकः दक्षो दक्षादिवन्द्यश्च ज्ञानवादप्रवर्तकः शब्दब्रह्ममयात्मा च शब्दब्रह्मप्रकाशवान् ग्रसिष्ठः प्रभविष्णुश्च सहिष्णुर्विगतान्तरः विद्वत्तमो महावन्द्यो विशालोत्तमवाङ्मुनिः ब्रह्मविद्ब्रह्मभावश्च ब्रह्मर्षिर्ब्राह्मणप्रियः ब्रह्मा ब्रह्मप्रकाशात्मा ब्रह्मविद्याप्रकाशनः अत्रिवंशप्रभूतात्मा तापसोत्तमवन्दितः आत्मवासी विधेयात्मा छात्रवंशविवर्धनः प्रवर्तनो निवृत्तात्मा प्रलयोदकसन्निभः नारायणो महागर्भो भार्गवप्रियकृत्तमः सङ्कल्पदुःखदलनः संसारतमनाशनः त्रिविक्रमस्त्रिधाकारः त्रिमूर्तिस्त्रिगुणात्मकः भेदत्रयहरश्चैव तापत्रयनिवारकः दोषत्रयविभेदी च संशयार्णवखण्डनः असंशयो ह्यसम्मूढो ह्यवादी राजवन्दितः राजयोगी महायोगी स्वभावगलितोऽपि च पुण्यश्लोकः पवित्राङ्घ्रिः ध्यानयोगपरायणः ध्यानस्थो ध्यानगम्यश्च विधेयात्मा पुरातनः अविज्ञेयोऽन्तरात्मा च मुख्यबिम्बसनातनः जीवसञ्जीवनो जीवः चिद्विलासश्चिदाश्रयः महेन्द्रो मरमान्यश्च योगीन्द्रो योगवित्तमः योगधर्मश्च योगश्च तत्त्वं तत्त्वविनिश्चयः नैकबाहुरनन्तात्मा नैकनामपराक्रमः नैकाक्षी नैकपादश्च नाथनाथोत्तमोत्तमः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्ररूपदृक्चैव सहस्रारमयोद्भवः त्रिपादपुरुषश्चैव त्रिपादूर्ध्वमथापि च त्र्यम्बकश्च महावीर्यो योगवीर्यविशारदः विजयी विनयी जेता वीतरागे विराजितः रुद्रो रौद्रो महाभीमः प्राज्ञमुख्यः सदा शुचिः अन्तर्ज्योतिरनन्तात्मा प्रत्यगात्मा निरन्तरः अरूपश्चात्मरूपश्च सर्वभावविनिर्वृतः अन्तःशून्यो बहिःशून्यः शून्यात्मा शून्यभावनः अन्तःपूर्णो बहिःपूर्णः पूर्णात्मा पूर्णभावनः अन्तस्त्यागी बहिस्त्यागी त्यागात्मा सर्वयोगवान् अन्तर्यागी बहिर्यागी सर्वयोगपरायणः अन्तर्भोगी बहिर्भोगी सर्वभोगविदुत्तमः अन्तर्निष्ठो बहिर्निष्ठः सर्वनिष्ठामयोऽपि च बाह्यान्तरविमुक्तश्च बाह्यान्तरविवर्जितः शान्तः शुद्धो विशुद्धश्च निर्वाणः प्रकृतेः परः अकालः कालनेमी च कालकालो जनेश्वरः कालात्मा कालकर्ता च कालज्ञः कालनाशनः कैवल्यपददाता च कैवल्यसुखदायकः कैवल्यकलना
निराधारो निर्भरो हर्षवर्धनः हृदयस्थो हृषीकेशो गोविन्दो गर्भवर्जितः सकलागमपूज्यश्च निगमो निगमाश्रयः पराशक्तिः पराकीर्तिः परावृत्तिर्निधिस्मृतिः परविद्या पराक्षान्तिः विभक्तिर्युद्धसद्गतिः स्वप्रकाशप्रकाशात्मा परसंवेदनात्मकः स्वसेव्यः सविदां स्वात्मा स्वसंवेद्यो नखः क्षमी स्वानुसन्धानशीलात्मा स्वानुसन्धानगोचरः स्वानुसन्धानशून्यात्मा स्वानुसन्धानाश्रयोऽपि च स्वबोधदर्पणो भङ्गः कन्दर्पकुलनाशनः ब्रह्मचारी ब्रह्मवेत्ता ब्राह्मणो ब्रह्मवित्तमः तत्त्वबोधः सुधावर्षः पावनः पापपावकः ब्रह्मसूत्रविधेयात्मा ब्रह्मसूत्रार्थनिर्णयः आत्यन्तिको महाकल्पकः सङ्कल्पावर्तनाशनः आदिव्याधिहरश्चैव संशयार्णवशोषकः तत्त्वात्मज्ञानसन्देशो महानुभवभावितः आत्मानुभवसम्पन्नः स्वानुभावसुखाश्रयः अचिन्त्यश्च बृहद्भानुः प्रमदोत्कर्षनाशनः अनिकेतप्रशान्तात्मा शून्यवासा जगद्वपुः चिद्गतिश्चिन्मयश्चक्रे मायाचक्रप्रवर्तकः सर्ववर्णविदारम्भे सर्वारम्भपरायणः पुराणः प्रवरो दाता सुन्दरः कनकाङ्गदे अनसूयात्मजो दत्तः सर्वज्ञः सर्वकामदः कामजित्कामपालश्च कामी कामप्रदागमः कामवान् कामवेशश्च सर्वकामनिवर्तकः सर्वकर्मफलोत्पत्तिः सर्वकामफलप्रदः सर्वकर्मफलैः पूज्याः सर्वकर्मफलाश्रयः विश्वकर्मा कृतात्मा च कृतज्ञः सर्वसाक्षिकः सर्वारम्भपरित्यागी जडोन्मत्तपिशाचवान् भिक्षुर्भिक्षाकरश्चैव भैक्षाहारे निराश्रमे अकूलश्चानुकूलश्च विकलश्चाकलोऽपि च जटिलो वनचारी च दण्डी च मुण्डिगण्डिनो देहधर्मविहीनात्मा च एकाकी सङ्गवर्जितः आश्रम्यनाश्रमारम्भो नाचारे कर्मवर्जितः असन्देही च सन्देही न किञ्चिन्न च किञ्चनः न देही देहशून्यश्च न भावी भावनिर्गतः न ब्रह्म च परब्रह्म स्वयमेव निराकुलः अनघश्च गुरुश्चैव नाथनाथोत्तमो गुरुः द्विभुजः प्राकृतश्चैव जनकश्च पितामहः अनात्मा न च नानात्मा नीतिर्नीतिर्मताम्बरः सहजः सदृशः सिद्धश्चैकश्चिन्मात्र एव च न कर्ता चापि कर्ता च भोक्ता भोगविवर्जितः तुरीयस्तुरीयातीतः स्वच्छः सर्वमयोऽपि च सर्वाधिष्ठानरूपश्च सर्वध्येयविवर्जितः सर्वलोकनिवासात्मा सकलोत्तमवन्दितः देहवृद्देहकृच्चैव देहात्मा देहभावनः देही देहविभक्तश्च देहाभावप्रकाशनः लयस्थो लयविच्चैव लयाभावश्च बोधवान् लयातीतो लयस्यान्तो लयभावनिवारणः विमुखः प्रमुखश्चैव प्रत्यङ्मुखवदाचरन् विश्वभुग्विश्वधृड्विश्वो विश्वक्षेमकरोऽपि च अविक्षिप्तो प्रमादी च परर्दिः परमार्थधृक् स्वानुभावविहीनश्च स्वानुभावप्रकाशनः
निरिन्द्रियश्च निर्बुद्धिः निराभासो निराकृतः निरहङ्कारश्च रूपात्मा निर्वपुः सकलाश्रयः शोकदुःखहरश्चैव भोगमोक्षफलप्रदः सुप्रसन्नश्च सूक्ष्मश्च शब्दब्रह्मार्थसङ्ग्रहः आगमापायशून्यश्च स्थानदश्च सताङ्गतिः अकृतः सुकृतश्चैव कृतकर्मविनिर्वृतः भेदत्रयहरश्चैव देहत्रयविनिर्गतः सर्वकाममयश्चैव सर्वकामनिवर्तकः सिद्धेश्वरो जरः पञ्चबाणदर्पहुताशनः चतुरक्षरबीजात्मा स्वभोश्चित्कीर्तिभूषणः अगाधबुद्धिरक्षुब्धः चन्द्रसूर्याग्निलोचनः यमदंष्ट्रोतिसंहर्ता परमानन्दसागरः लीलाविश्वम्भरो भानुः भैरवो भीमलोचनः ब्रह्मचर्माम्बरः कालश्चाचलश्चालनान्तकः आदिदेवो जगद्योनिः वासवारिविमर्दनः विकर्मकर्मकर्मज्ञश्चानन्यगमकोगमः अबद्धकर्मशून्यश्च कामरागकुलक्षयः योगान्धकारमथनः पद्मजन्मादिवन्दितः भक्तकामोऽग्रजश्चक्रे भावनिर्भारभावकः भेदान्तको महानग्र्यो निगूहो गोचरान्तकः कालाग्निशमनः शङ्खचक्रपद्मगदाधरः दीप्तो दीनपतिः शास्ता स्वच्छन्दो मुक्तिदायकः व्योमचर्माम्बरो भेत्त भस्मदारीधराधरः धर्मगुप्तश्चान्वयात्मा व्यतिरेकार्थनिर्णयः एकोनेकगुणाभासो भासनिर्भासवर्जितः भावाभावस्वभावात्मा भावाभावविभाववित् योगी हृदयविश्रामोऽनन्तविद्याविवर्धनः विघ्नान्तकस्त्रिकालज्ञः तत्त्वात्मज्ञानसागरः नामरूपात्मकं चैव अवाङ्मानसगोचरं सर्वं दत्तात्मकं विश्वं